संवत्सरमेतद्व्रतञ्चरेत् द्वौ वा मासौ नियमः समासेन तस्मिन्नियमविशेषाः त्रिश्रवणमुदकोपस्पर्शी चतुर्थकालपानभक्तः स्यात् अहरहर्वा वैक्षमस्नीयात् औदुम्बरीभिः समिद्भिरग्निम् परिचरेत् पुनर्मामैत्विन्द्रियमित्येतेनानुवाकेन उद्धृतपरिपूताभिरद्भिः कार्यम् कुर्वीत असञ्चयवान् अग्नये वायवे सूर्याय ब्रह्मणे प्रजापतये चन्द्रमसे नक्षत्रेभ्यः ऋतुभ्यः संवत्सराय अरुणायारुणायेति व्रतहोमाः प्रवर्ज्यवदादेशः अरुणाः काण्डऋषयः अरण्ये धीयेरन् भद्रम् कर्णेभिरिति द्वे जपित्वा महानाम्नीभिरुतगुम् सग्गुम् स्पर्श्य तमाचार्यो दद्यात् शिवानः सन्तमेत्योषधीरा लभते सुमृणीकेति भूमिम् एवमपवर्गे धेनुर्दक्षिणा गगुम् संवासश्चक्षौमम् अन्यद्वा शुक्लम् यथा शक्तिवा एवग्गुस्वाध्यायधर्मेण अरण्ये धीयीत तपस्वी पुण्यो भवति तपस्वी पुण्यो भवति ॐ भद्रम् कर्णेभिः शृणुयाम देवाः भद्रम् पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः यसेम देवहितम् यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति न बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः शान्तिः।